महाकालेश्वराय नमः। नीलकण्ठेश्वराय नमः। रावणकृत श्री शिवताण्डवस्तोत्रद्वारा अर्चनम्। ॐ जटाटवीगलज्जलप्रवाहवावितस्थले गलेवलम्बलम्बितं भुजङ्गतुङ्गमालिकां टमट्टमट्टमट्टमन्निनादमट्टमर्वयं चकालचण्डताण्डवं तनोतु नः शिव। जटाकटाहसम्भ्रमभ्रमङ्गजं पनिर्धरे विलोलवीचिवल्लरी विराजमानमूर्धने धगद्धगद्धगज्ज्वलङ्गलाटपट्टपावके किशोरचन्द्रशेखरे रतिप्रदक्षिणं मम धराधरे धनन्धरे विलासबन्धुबन्धुना पुनर्दिगन्तसन्तति प्रमोदमानमानसे कृपाकटाक्षधोरणे निरुद्धदुर्धरापदि क्वचिद्दिगम्बरे मनो विनोदमे सुवासुरे जटाभुजङ्ग उच्चरीयमेतुरे मनो विनोदमद्भुतं विभत्सभूतभर्तरि सहस्रलोचनप्रदत्तभेषलेकशेखरप्रसूनधूलिधोरणे विधूतराङ्गिपीठभोगुजङ्गराजमालयानि वज्रजाटजूट। महाकालेश्वराय नमः। नीलकण्ठेश्वराय नमः। रावणकृत श्री शिवताण्डवस्तोत्रद्वारा।